नमस्ते मित्राणि, अहम् अग्रामर् किरणकुमारः अस्मि। भवतां सर्वेषां मम माय स्टूडेंट्स् एजुकेशन नामक यूट्यूब चैनल मध्ये हार्दं स्वागतं करोमि। मित्राणि, अद्य वयं बालतोषिणी इति रम्यपुस्तकं पठिष्यामः। कृपया मम चैनलम् अवश्यं सब्स्क्राइब कुर्वन्तु। यदि एषः वीडियो रोचते तर्हि कमेंट द्वारा अनुभवम् अवश्यं सूचयन्तु। मित्राणि, अस्मिन् वीडियो मध्ये वयं द्वितीय पाठ्यक्रमस्य षड्बिन्दुतः दशमं बिन्दुपर्यन्तम् अभ्यासं करिष्यामः। मित्राणि, सूचनामस्ति, अतः शब्दाः सन्ति, तेषाम् उपयोगं करोतु। उचिते स्तम्भे वाक्यानि लिखतु। शब्दाः सन्ति आसन्दः, युतकं, वृक्षः, घटी, नौका, फलं, पेटिका, दीपः, माला, लेखनी, घटः, पात्रम्, आपणः, द्वारं, पर्णं, बालः, लता, चित्रम्। उदाहरणमस्ति, सः आसन्दः, सा घटी, तत् पात्रम्। यदि शब्दः पुल्लिङ्गः अस्ति तर्हि सः आगच्छति, स्त्रीलिङ्गे अस्ति तर्हि सा, नपुंसकलिङ्गे अस्ति तर्हि तत्। सः आपणः, सः वृक्षः, सः दीपः, सः घटः, सः बालः, सा नौका, सा पेटिका, सा माला, सा लेखनी, सा लता, तत् युतकं, तत् फलं, तत् पर्णं, तत् द्वारं, तत् चित्रम्। सप्तमं बिन्दु अस्ति, सूचनामस्ति, अकस्मात् भवान् कतिचन ऐतिहासिक पुरुषान् पश्यति, तेषां परिचयं कथं करोति? ऐतिहासिक पुरुषाः सन्ति अर्जुनः, कर्णः, भीष्मः, दुर्योधनः, कुबेरः, कुचेलः। उदाहरणमस्ति, एषः अर्जुनः, एषः वीरः। तदनुसारम् एषः कर्णः, एषः दयालुः, एषः भीष्मः, एषः सज्जनः, एषः दुर्योधनः, एषः दुर्जनः, एषः कुबेरः, एषः धनिकः, एषः कुचेलः, एषः दरिद्रः। अष्टमं बिन्दु, सूचनामस्ति, रामायणं महाभारतं जानाति वा? शब्दाः सन्ति, वाक्यानि लिखतु। शब्दाः कंसः, वाल्मीकि, रामः, व्यासः, आञ्जनेयः, रावणः। उदाहरणमस्ति, यः रामायणस्य लेखकः सः वाल्मीकि। तदनुसारं यः कृष्णस्य मातुलः सः कंसः, यः सीतायाः पतिः सः रामः, यः महाभारतस्य लेखकः सः व्यासः, यः रामस्य भक्तः सः आञ्जनेयः, यः लङ्कायाः नृपः सः रावणः। सूचनामस्ति, रामायण महाभारत नायिकाः सन्ति, वाक्यानि लिखतु। सुभद्रा, अहल्या, मंदोदरी, गांधारी, द्रौपदी, उर्मिला। उदाहरणमस्ति, या गौतमस्य पत्नी सा अहल्या। तदनुसारं या अर्जुनस्य पत्नी सा सुभद्रा, या रावणस्य पत्नी सा मंदोदरी,
या धृतराष्ट्रस्य पत्नी सा गान्धारी, या द्रुपदस्य पुत्री सा द्रौपदी, या लक्ष्मणस्य पत्नी सा उर्मिला। उदाहरणं पश्यतु, वाक्यं लिखतु। कालिदासः, देशः, पादुका, रामः, कथायुक्तं, व्यासः इत्यादीनां शब्दाः सन्ति। जनगणमन, पादुकासहस्रं, महाभारतं, मेघदूतम्। उदाहरणमस्ति यत् देशस्य गीतं तत् जनगणमन। तदनुसारं यत् कालिदासस्य काव्यं तत् मेघदूतम्। यत् पादुकायाः स्तोत्रं तत् पादुकासहस्रम्। यत् रामस्य अयनं तत् रामायणम्। यत् कथायुक्तं तत् कथापुस्तकम्। यत् व्यासस्य पुस्तकं तत् महाभारतम्। धन्यवादः मित्राणि। यदि अयं पाठः भवतां कृते उपयोगी अभवत् तर्हि कृपया चैनलं सब्स्क्राइबं कुर्वन्तु तथा भवन्तः अभिप्रायः कमेण्ट् मध्ये स्थापयन्तु। पुनः अपि शिक्षायाः यात्रायां मिलामः। शुभं भवतु।